आदित्यहृदयं स्तोत्रम् ततो युद्धपरिश्रान्तम् समरे चिन्ताय स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धसमुपस्थितम् दैवतैश्च समागम्य दृष्टुमप्यगतो रणम् उपगम्य ब्रवीद्रामम्। अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वनारीवत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवाहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् रश्मिमन्तं समुद्यन्तं देवासुरुडु नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मि भवनः येषा देवासुरगणं लोकान् पाति गभस्तिभिः येषा ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपम्पतिः पितरो वासव असाध्य हिष्विनौ मारुतो मनुः वायुर्वै प्रजाप्राण ऋतुकर प्रभाकर आदित्य सवितासुर खगः पुषगभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यकेतदिवाकरः हरिदश्वः सहराचिः सप्तसप्तिमरीचिमान् तिमिरोमं धनशम्भुस्तवश्च मार्ताण्डयांशुमान् हिरण्यगर्भः शिशिर स्तपनो भास्कर रविः अग्निगर्भोदिते हि पुत्र शङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्समपरगः घनवृष्टिरपं मित्रो विन्ध्यावीतिप्लवङ्गमः अतापि मण्डलिमृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रतग सर्वा भवोद्भवः नक्षत्रग्रहतरणम् अधिपो विश्वभवनः तेजसामपि तेजस्विवादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाद्रये नमः ज्योतिर्गणं पतये दिनाधिपतये नमः जय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रमशो आदित्याय नमो नमः नाम उग्राय वीराय सारंगाय नमो नमो नाम पद्मप्रबोधाय माक्ताण्डाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय विपुषे नमः तमोग्राय विमग्नाय शत्रुघ्नाय मितात्मने कृदघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामी कराभय वह्नये विश्वकर्मणे नमोस्तमो भिघ्नान्नाय रुचये लोकसाक्षिणे नाशायत्येष वैभूतं तदैव सृजति प्रभुः नायत्य
सूर्येश तपत्येष वर्षत्येष गभस्तिभिः येषा सुप्तेश्जगर्ति भूतेषु परिनिष्ठितः येषा एवाग्निहोत्रिं च फलं चैवाग्निहोत्रिणां वेदश्च क्रतवश्चैव क्रतोनोऽप्यलमेव च येयानि वृत्त्यानि लोकेषु सर्वा एषा रवि प्रभु येन मापात्सु कृच्छ्रेषु कान्तरेषु भयेषु च कीर्दयन् पुरुषः कश्चिन्न वसिदति राघव पूजयस्वैनमेकग्रो देवैरं जगत्पतिं एतत्त्रिगुणितं जप्पा अर्घैष विजयैष मस्कञ्चने मराभावोरे भवन्तुं भविष्यसि एवं पातले दस्त्युमृगं च यभोगतं एतच्छुत्वा भवार्धराज यष्टसोपभवत्करा कायवाससुप्तेतं रथातयभात्पमां मोरिक्तं कीचजप्पा काटिर्मुं हच्छमवर्गव केचनं मुच्छुतित्पुप्पा कारारायरीर्यमा शुभवरं प्रेक्ष्यवृतां योत्थाय सरुभागमं सर्वयत्नेन महता भागस्य द्रुतो भव अथा रविया वयं हि चरा